वस्त्रम् विश्वेशं विश्वरूपं त्रिभुवनदिनकं चन्द्रमयीर्दीप्तगात्रम् जत्रायां गुण्डिभ्यां सह जगदधिपं श्रीजगन्नाथदेवम् सत्कीर्तिर्मलं दशस्सु कविता पंडित्यमारोग्यता वादेवकपतुता कुले चतुरता गंभीर्यमक्षोभ्यता प्रागभ्यं प्रभुता गुणे निपुणता जस्य प्रसादात् भवेत् तन्वन्दे प्रदम्। श्री गुरुभ्यो नमः सभाभ्यः सभापतिभ्यश्च मान्याः परम सम्माननीयाः संस्कृत दिवस महोत्सवस्य अस्याः सभायाः सभापतयः अध्यक्षचराः अस्माकं संस्कृत महाविद्यालयस्य श्रीमन्तः चन्द्रशेखर त्रिपाठी महोदयाः अस्माकं लब्धावसरः संस्कृत शिक्षकाः विघ्नेश्वर मिश्र महोदयाः सारस्वतातिथयः श्रीमन्तः विघ्नराजपण्डा महोदयाः गजपति संस्कृत शिक्षक संगठनस्य सभापति महोदया श्रीमत्याः शुभलक्ष्मी महोदयाः अग्रे समुपस्थिताः संस्कृत विद्वांसः विदुष्यश्च पुनश्च अस्माकं महाविद्यालयस्य श्रद्धेयाः छात्राः महतः आनन्दस्य विषयः अद्य यत् वयं संस्कृत दिवसम् अद्य परिपालयामः। मम अहं भवद्भ्यः सर्वेभ्यः विद्वद्भ्यः विद्वज्जनेभ्यः अभिनन्दयामि स्वागते करोमि। पुनश्च अस्माकं महाविद्यालय पक्षतः अभिवादनं ज्ञापयामि। भवन्तः सर्वे जानन्ति संस्कृत भाषा प्राचीनतमा भाषा। संस्कृत भाषां देवभाषा वेदभाषा इति कथयन्ति। संस्कृतम् अस्माकं जीवनं संस्कृतेन एव अस्माकं उदरपोषणम् इदानीं भवति। तर्हि संस्कृतं पठित्वा अद्य अस्माकम् उदरपोषणं वयं कुर्मः, परन्तु तस्याः संस्कृतभाषायाः कृते अस्माकं किञ्चित् अवधानम् अवश्यमस्ति। भवन्तः जानन्ति सर्वे संस्कृतं नाम परिष्कृतं परिशुद्धं व्याकरणरहितं तदेव संस्कृतं। संस्कृतानां भाषा संस्कृत भाषा। प्राचीनैः मुनिऋषिभिः भाषागतदोष परिष्कारेण अपशब्दादिदोष निवारणेन या भाषा देववाणी इति व्यवह्रियते एषा भाषा अस्माकं प्राणरूपिणी सत्पथ प्रदर्शिनी आचार विचार प्रवर्तिनी कर्तव्य बोधिनी तथा लोकद्वय हितसंपादिनी च। संस्कृत भाषा विश्वस्य प्राचीनतमा भाषा अस्ति। एतस्याः शब्दभण्डागारात् समस्ताः भाषाः यथेष्ट प्राप्नुवन्ति। एतस्याः आहारेण एव
भारतीय भाषाः तथा पाश्चात्य भाषाश्च परिपुष्टाः समर्थिताः। संस्कृत भाषया अनुशीलनेन निर्दिष्टस्य मार्गस्य अनुसरणेन च शान्तिः सुखं ज्ञानं च सुलभं भवति। संस्कृतं ज्ञानी मनुष्यः भ्रष्टाचारतः सुदूरं तिष्ठति। संस्कृत ज्ञानी मनुष्यः भ्रष्टाचारतः सुदूरं तिष्ठति। अनया भाषया मनुष्यः मनुष्यस्य आस्तिकता वर्धते, पापकर्मणः विभेति। संस्कृतानुरागी प्राणिमात्रे स्नेहति। संस्कृतानुरागी संस्कृतज्ञः सर्वदा मातृपितृभक्तिः, गुरुजन सेवा, आदेश पालनं, कर्तव्य परायणता, राष्ट्र प्रेम, विश्व बंधुता च इत्यादीनि संस्कृत शिक्षायाः सुंदरतमानि मधुराणि फलानि सन्ति। प्राचीन कालादेव संस्कृत भाषा न तु शास्त्रीय भाषा अपितु लोकानां जनसाधारणानां कथित भाषा आसीत्। प्राचीन काले सर्वे जनाः संस्कृतेनैव वार्तालापं कुर्वन्ति स्म। भवन्तः जानन्ति संस्कृत विद्वान् आसीत्। कश्चन विद्वान् पुष्पगाञ्जत मण्डन मिश्रस्य गृहं कुत्र वर्तते? तस्मिन्नेव समये केचन काश्चन नार्यः उक्तवन्तः, स्वतः प्रमाणं परतः प्रमाणं, गिराङ्गना तत्र गिरः गिरन्ति, द्वादस्थलीडां तरसन्निविष्टः, जानीहि तन्मन्ननं पण्डितौकः। तत्र गिराङ्गनाः वीरः वदन्ति, संस्कृत भाषा वदन्ति, स एव तदेव पंडित मण्डन मिश्र महोदयस्य तदेव गृहं यत्र गिराङ्गनाः देवभाषां कथयन्ति। तर्हि यद्यपि पक्षिणः यद्यपि संस्कृतभाषां उक्तवन्तः, कथोपकथनं कृतवन्तः, तर्हि मनुष्याणां का कथा? परन्तु अधुना संस्कृतस्य वसन्तसमयः प्रचलति। जानन्ति वसन्तसमये वृक्षाणां पत्राणि न सन्ति, न विद्यन्ते। वसन्तसमयः इदानीं संस्कृतस्य प्रचलति। वर्षाः आगमिष्यन्ति, पुनश्च संस्कृतवृक्षाः पल्लवितः भविष्यति। नात्र संशयः काच्यः, भवन्तः अधीराः अधज्याः न भवन्तु, भवन्तः सुहृदाः भवन्तु, कर्तव्यं कुर्वन्तु। अवश्यं संस्कृतवृक्षाः पल्लवितः भविष्यति। भवतां यादृशसमस्यापि समस्यायाः समाधानं नूनं भविष्यति इति अहं चिन्तयामि। विलम्बेन कार्यसिद्धिः जानन्ति भवन्तः। भवतु विलम्बस्तावत् अवश्यमेव भविष्यति। श्रद्धया स्थातव्यं भवद्भिः। पुनश्च संस्कृत भाषा अस्माकं वैज्ञानिकी भाषा। अस्माकं पठनसमये रटित्वा एव वयं पठितवन्तः संस्कृतं। परन्तु इदानीन्तन छात्राः तथा न दृश्यन्ते। अस्मत्पुरुषाः ते न सन्ति। ते रटनं कृत्वा पठितुं तेषाम् इच्छा नास्ति। अस्माकं विघ्नेश्वर महोदयाः उक्तवन्तः यत् महाराजा कृष्णचंद्र महाविद्यालये ऐषमः MA कक्षा उन्मुक्ता।
प्रारब्ध एम.ए. कक्षा ये तावत् सांस्कृतिक एम.ए. कर्तुम् इच्छन्ति ते अवश्यम् आवेदनं करिष्यन्ति भविष्यत्काले। तर्हि तत्र यः पाठ्यक्रमः भविष्यति तत्तु रटनपाठ्यक्रमः न। तत्र रटनं नास्ति। छात्राः यथा पश्यन्तु तावत् इदानीम् अस्माकं मेडिकल साइंस अस्ति। तर्हि मेडिकल साइंस अपि संस्कृतभाषया छात्राः पठिष्यन्ति। बट्नी अस्ति, बट्नी अपि संस्कृतछात्राः संस्कृतमाध्यमेन पठिष्यन्ति। ज्योतिषशास्त्रम् अस्ति, रसायनशास्त्रम् अस्ति, पदार्थविज्ञानं वर्तते। एतत् सर्वं संस्कृतमाध्यमेन पठनं भवतु इति अस्माकम् इच्छा वर्तते। छात्राः यूजीसी पाठ्यक्रमे यथा उत्तीर्णाः भविष्यन्ति यूजीसी परीक्षायां तथैव